श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। शशिप्रकाशवदनाः शशिप्रकाशवदनाः चारुकुण्डलभूषिताः चारुकुण्डलभूषिताः शशिप्रकाशवदनाः शशिप्रकाशवदनाः चारुकुण्डलभूषिताः चारुकुण्डलभूषिताः अम्लानमाल्याभरणा अम्लानमाल्याभरणा ददर्श हरियूथपः ददर्श हरियूथपः अम्लानमाल्याभरणा अम्लानमाल्याभरणा ददर्श हरियूथपः ददर्श हरियूथपः शशिप्रकाशवदनाः चारुकुण्डलभूषिताः अम्लानमाल्याभरणा ददर्श हरियूथपः नृत्तवादित्रकुशला नृत्तवादित्रकुशला राक्षसेन्द्रभुजाङ्गगाः राक्षसेन्द्रभुजाङ्गगाः नृत्तवादित्रकुशला नृत्तवादित्रकुशला राक्षसेन्द्रभुजाङ्गगाः राक्षसेन्द्रभुजाङ्गगाः वराभरणधारिण्यः वराभरणधारिण्यः निषण्णा ददृशे हरिः निषण्णा ददृशे हरिः वराभरणधारिण्यः वराभरणधारिण्यः निषण्णा ददृशे हरिः निषण्णा ददृशे हरिः नृत्तवादित्रकुशला राक्षसेन्द्रभुजाङ्गगाः वराभरणधारिण्यः निषण्णा ददृशे हरिः वज्रवैडूर्यगर्भाणि वज्रवैडूर्यगर्भाणि श्रवणान्तेषु योषिताम् श्रवणान्तेषु योषिताम् वज्रवैडूर्यगर्भाणि वज्रवैडूर्यगर्भाणि श्रवणान्तेषु योषिताम् श्रवणान्तेषु योषिताम् ददर्शतापनीयानि ददर्शतापनीयानि कुण्डलान्यङ्गदानि च कुण्डलान्यङ्गदानि च ददर्शतापनीयानि ददर्शतापनीयानि कुण्डलान्यङ्गदानि च कुण्डलान्यङ्गदानि च वज्रवैडूर्यगर्भाणि श्रवणान्तेषु योषिताम् ददर्शतापनीयानि कुण्डलान्यङ्गदानि च तासां चन्द्रोपमैर्वक्त्रैः तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः शुभैर्ललितकुण्डलैः तासां चन्द्रोपमैर्वक्त्रैः तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः शुभैर्ललितकुण्डलैः विरराजविमानं तत् विरराजविमानं तत् नभस्तारागणैरिव नभस्तारागणैरिव विरराजविमानं तत् विरराजविमानं तत् नभस्तारागणैरिव नभस्तारागणैरिव तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः विरराजविमानं तत् नभस्तारागणैरिव मदव्यायामखिन्नास्ता मदव्यायामखिन्नास्ता राक्षसेन्द्रस्य योषितः राक्षसेन्द्रस्य योषितः मदव्यायामखिन्नास्ता मदव्यायामखिन्नास्ता राक्षसेन्द्रस्य योषितः राक्षसेन्द्रस्य योषितः तेषु तेष्ववकाशेषु तेषु तेष्ववकाशेषु प्रसुप्तास्तनुमध्यमाः प्रसुप्तास्तनुमध्यमाः तेषु तेष्ववकाशेषु तेषु तेष्ववकाशेषु प्रसुप्तास्तनुमध्यमाः प्रसुप्तास्तनुमध्यमाः मदव्यायामखिन्नास्ता राक्षसेन्द्रस्य योषितः
तेषु तेष्ववकाशेषु प्रसुप्तास्तनुमध्यमाः अङ्गहारैस्तथैवान्या अङ्गहारैस्तथैवान्या कोमलैर्नृत्तशालिनी कोमलैर्नृत्तशालिनी अङ्गहारैस्तथैवान्या अङ्गहारैस्तथैवान्या कोमलैर्नृत्तशालिनी कोमलैर्नृत्तशालिनी विन्यस्तशुभसर्वाङ्गी विन्यस्तशुभसर्वाङ्गी प्रसुप्ता वरवर्णिनी प्रसुप्ता वरवर्णिनी विन्यस्तशुभसर्वाङ्गी विन्यस्तशुभसर्वाङ्गी प्रसुप्ता वरवर्णिनी प्रसुप्ता वरवर्णिनी अङ्गहारैस्तदैवान्या कोमलैर्नृत्तशालिनी विन्यस्तशुभसर्वाङ्गी प्रसुप्ता वरवर्णिनी काश्चिद्वीणां परिष्वज्य काचिद्वीणां परिष्वज्य प्रसुप्ता सम्प्रकाशते प्रसुप्ता सम्प्रकाशते काचिद्वीणां परिष्वज्य काचिद्वीणां परिष्वज्य प्रसुप्ता सम्प्रकाशते प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णेव महानदी प्रकीर्णेव नलिनी पोतमाश्रिता नलिनी पोतमाश्रिता महानदी प्रकीर्णेव महानदी प्रकीर्णेव नलिनी पोतमाश्रिता नलिनी पोतमाश्रिता काचिद्वीणा परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदी प्रकीर्णेव नलिनी पोतमाश्रिता अन्या कक्षगतेनैव अन्या कक्षगतेनैव मड्डुकेनासिते क्षणा मड्डुकेनासिते क्षणा अन्या कक्षगतेनैव अन्या कक्षगतेनैव मड्डुकेनासिते क्षणा मड्डुकेनासिते क्षणा प्रसुप्ता भामिनी भाति प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सला बालपुत्रेव वत्सला प्रसुप्ता भामिनी भाति प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सला बालपुत्रेव वत्सला अन्या कक्षगतेनैव मड्डुकेनासिते क्षणा प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सला पटहं चारु सर्वाङ्गी पटहं चारु सर्वाङ्गी पीड्यशेते शुभस्तनी लीड्यशेते शुभस्तनी पटहं चारु सर्वाङ्गी पटहं चारु सर्वाङ्गी पीड्यशेते शुभस्तनी लीड्यशेते शुभस्तनी चिरस्य रमणं लब्ध्वा चिरस्य रमणं लब्ध्वा परिष्वज्येव भामिनी परिष्वज्येव भामिनी चिरस्य रमणं लब्ध्वा चिरस्य रमणं लब्ध्वा परिष्वज्येव भामिनी परिष्वज्येव भामिनी पटहं चारु सर्वाङ्गी लीड्यशेते शुभस्तनी चिरस्य रमणं लब्ध्वा परिष्वज्येव भामिनी काचिद्वंशं परिष्वज्य काचिद्वंशं परिष्वज्य सुप्ता कमललोचना सुप्ता कमललोचना काचिद्वंशं परिष्वज्य काचिद्वंशं परिष्वज्य सुप्ता कमललोचना सुप्ता कमललोचना ग्रहप्रियतमं गृह्य प्रियतमं गृह्य सकामेव च कामिनी सकामेव च कामिनी ग्रहप्रियतमं गृह्य प्रियतमं गृह्य सकामेव च कामिनी सकामेव च कामिनी काचिद्वंशं परिष्वज्य सुप्ता कमललोचना प्रियतमं गृह्य सकामेव च कामिनी विपञ्चीं परिगृह्यान्या विपञ्चीं परिगृह्यान्या
नियता नृत्तशालिनी नियता नृत्यशालिनी विपञ्चीं परिगृह्यान्य विपञ्चीं परिगृह्यान्य नियता नृत्तशालिनी नियता नृत्यशालिनी निद्रावशम् अनुप्राप्ता निद्रावशम् अनुप्राप्ता सह कान्तेव भामिनी सह कान्तेव भामिनी निद्रावशम् अनुप्राप्ता निद्रावशम् अनुप्राप्ता सह कान्तेव भामिनी सह कान्तेव भामिनी विपञ्चीं परिगृह्यान्य नियता नृत्यशालिनी निद्रावशम् अनुप्राप्ता सह कान्तेव भामिनी अन्या कनकसङ्काशैः अन्या कनकसङ्काशैः मृदुपीनैर्मनोरमैः मृदुपीनैर्मनोरमैः अन्या कनकसङ्काशैः अन्या कनकसङ्काशैः मृदुपीनैर्मनोरमैः मृदुपीनैर्मनोरमैः मृदङ्गं परिपीड्याङ्गैः मृदङ्गं परिपीड्याङ्गैः प्रसुप्ता मत्तलोचना प्रसुप्ता मत्तलोचना मृदङ्गं परिपीड्याङ्गैः मृदङ्गं परिपीड्याङ्गैः प्रसुप्ता मत्तलोचना प्रसुप्ता मत्तलोचना अन्या कनकसङ्काशैः मृदुपीनैर्मनोरमैः मृदङ्गं परिपीड्याङ्गैः प्रसुप्ता मत्तलोचना भुजपार्श्वान्तरस्थेन भुजपार्श्वान्तरस्थेन कक्षगेन कृशोदरी कक्षकेन कृशोदरी भुजपार्श्वान्तरस्थेन भुजपार्श्वान्तरस्थेन कक्षगेन कृशोदरी कक्षकेन कृशोदरी पणवेन सहानिन्द्या पणवेन सहानिन्द्या सुप्ता मदकृतश्रमा सुप्ता मदकृतश्रमा पणवेन सहानिन्द्या पणवेन सहानिन्द्या सुप्ता मदकृतश्रमा सुप्ता मदकृतश्रमा भुजपार्श्वान्तरस्थेन कक्षकेन कृशोदरी पणवेन सहानिन्द्या सुप्ता मदकृतश्रमा डिण्डिमं परिगृह्यान्य डिण्डिमं परिगृह्यान्य तथैवासक्तडिण्डिमा तथैवासक्तडिण्डिमा डिण्डिमं परिगृह्यान्य डिण्डिमं परिगृह्यान्य तथैवासक्तडिण्डिमा तथैवासक्तडिण्डिमा प्रसुप्ता तरुणं वत्सं प्रसुप्ता तरुणं वत्सम् उपगुह्येव भामिनी उपगुह्येव भामिनी प्रसुप्ता तरुणं वत्सं प्रसुप्ता तरुणं वत्सम् उपगुह्येव भामिनी उपगुह्येव भामिनी डिण्डिमं परिगृह्यान्य तथैवासक्तडिण्डिमा प्रसुप्ता तरुणं वत्सम् उपगुह्येव भामिनी काचिदाडम्बरं नारी काचिदाडम्बरं नारी भुजसंयोगपीडितं भुजसंयोगपीडितं काचिदाडम्बरं नारी काचिदाडम्बरं नारी भुजसंयोगपीडितं भुजसंयोगपीडितं कृत्वा कमलपत्राक्षी कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता प्रसुप्ता मदमोहिता कृत्वा कमलपत्राक्षी कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता प्रसुप्ता मदमोहिता काचिदाडम्बरं नारी भुजसंयोगपीडितं कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता कलशीमपविध्यान्य कलशीमपविद्यान्य प्रसुप्ता भाति भामिनी प्रसुप्ता बालिभामिनी कलशीमपविध्यान्य कलशीमपविद्यान्य प्रसुप्ता भाति भामिनी प्रसुप्ता बालिभामिनी वसन्ते पुष्पशबला वसन्ते पुष्पशबला मालेव परिमार्जिता मालेव परिमार्जिता वसन्ते पुष्पशबला वसन्ते पुष्पशबला मालेव
मालेव परिमार्जिता मालेव परिमार्जिता कलशीमपविज्ञान्य प्रसुप्ता बालिभामिनी वसन्ते पुष्पशबला मालेव परिमार्जिता पाणिभ्यां च कुचौ काचित् पाणिभ्यां च कुचौ काचित् सुवर्णकलशोपमौ सुवर्णकलशोपमौ पाणिभ्यां च कुचौ काचित् पाणिभ्यां च कुचौ काचित् सुवर्णकलशोपमौ सुवर्णकलशोपमौ उपगूह्या बला सुप्ता उपगूह्या बला सुप्ता निद्रा बलपराजिता निद्रा बलपराजिता उपगूह्या बला सुप्ता उपगूह्या बला सुप्ता निद्रा बलपराजिता निद्रा बलपराजिता पाणिभ्यां च कुचौ काचित् सुवर्णकलशोपमौ उपगूह्या बला सुप्ता निद्रा बलपराजिता अन्या कमलपत्राक्षी अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना पूर्णेन्दुसदृशानना अन्या कमलपत्राक्षी अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना पूर्णेन्दुसदृशानना अन्या मालिङ्ग्यशुश्रोणी अन्या मालिङ्ग्यशुश्रोणी प्रसुप्ता मदविह्वला प्रसुप्ता मदविह्वला अन्या मालिङ्ग्यशुश्रोणी अन्या मालिङ्ग्यशुश्रोणी प्रसुप्ता मदविह्वला प्रसुप्ता मदविह्वला अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना अन्या मालिङ्ग्यशुश्रोणी प्रसुप्ता मदविह्वला आतोद्यानि विचित्राणि आतोद्यानि विचित्राणि परिष्वज्या परा स्त्रियः परिष्वज्या परा स्त्रियः आतोद्यानि विचित्राणि आतोद्यानि विचित्राणि परिष्वज्या परा स्त्रियः परिष्वज्या परा स्त्रियः निपीड्य च कुचैः सुप्ताः निपीड्य च कुचैः सुप्ताः कामिन्यः कामुकानिव कामिन्यः कामुकानिव निपीड्य च कुचैः सुप्ताः निपीड्य च कुचैः सुप्ताः कामिन्यः कामुकानिव कामिन्यः कामुकानिव आतोद्यानि विचित्राणि परिष्वज्या परा स्त्रियः निपीड्य च कुचैः सुप्ताः कामिन्यः कामुकानिव तासाम् एकान्तविन्यस्ते तासामेकान्तविन्यस्ते शयानां शयने शुभे शयानां शयने शुभे तासाम् एकान्तविन्यस्ते तासामेकान्तविन्यस्ते शयानां शयने शुभे शयानां शयने शुभे ददर्श रूपसम्पन्नाम् ददर्श रूपसम्पन्नाम् अपरां सकपि स्त्रियम् अपरां सकविस्त्रियम् ददर्श रूपसम्पन्नाम् ददर्श रूपसम्पन्नाम् अपरां सकपि स्त्रियम् अपरां सकविस्त्रियम् तासामेकान्तविन्यस्ते शयानां शयने शुभे ददर्श रूपसम्पन्नाम् अपरां सकविस्त्रियम् मुक्तामणिसमायुक्तैः मुक्तामणिसमायुक्तैः भूषणैः सुविभूषिताम् भूषणैः सुविभूषिताम् मुक्तामणिसमायुक्तैः मुक्तामणिसमायुक्तैः भूषणैः सुविभूषिताम् भूषणैः सुविभूषिताम् विभूषयन्तीमिव तत् विभूषयन्तीमिव तत् स्वश्रिया भवनोत्तमम् स्वश्रिया भवनोत्तमम् विभूषयन्तीमिव तत् विभूषयन्तीमिव तत् स्वश्रिया भवनोत्तमम् स्वश्रिया भवनोत्तमम् मुक्तामणिसमायुक्तैः भूषणैः सुविभूषिता विभूषयन्तीमिव तत् स्वश्रिया भवनोत्तमम् गौरीं कनकवर्णाङ्गीं गौरीं कनकवर्णाङ्गीम् इष्टामन्तःपुरेश्वरीम् इष्टामन्तःपुरेश्वरीम् गौरीं कनकवर्णाङ्गीं
गौरीं कनकवर्णाङ्गीम् इष्टामन्तःपुरेश्वरीम् इष्टामन्तःपुरेश्वरीं कपिर्मन्दोदरीं तत्र कपिर्मन्दोदरीं तत्र शयानां चारुरूपिणीम् शयानां चारुरूपिणीं कपिर्मन्दोदरीं तत्र कपिर्मन्दोदरीं तत्र शयानां चारुरूपिणीम् शयानां चारुरूपिणीं गौरीं कनकवर्णाङ्गीम् इष्टामन्तःपुरेश्वरीं कपिर्मन्दोदरीं तत्र शयानां चारुरूपिणीं सतां दृष्ट्वा महाबाहुः सतां दृष्ट्वा महाबाहुः भूषिता मारुतात्मजः भूषिता मारुतात्मजः सतां दृष्ट्वा महाबाहुः सतां दृष्ट्वा महाबाहुः भूषिता मारुतात्मजः भूषिता मारुतात्मजः तर्कयामास सीतेति तर्कयामास सीतेति रूपयौवनसम्पदा रूपयौवनसम्पदा तर्कयामास सीतेति तर्कयामास सीतेति रूपयौवनसम्पदा रूपयौवनसम्पदा हर्षेण महता युक्तः हर्षेण महता युक्तः ननन्दहरियूथपः ननन्दहरियूथपः हर्षेण महता युक्तः हर्षेण महता युक्तः ननन्दहरियूथपः ननन्दहरियूथपः सदा दृष्ट्वा महाबाहुः भूषिता मारुतात्मजः तर्कयामास सीतेति रूपयौवनसम्पदा हर्षेण महता युक्तः ननन्दहरियूथपः आस्फोटयामास चुचुम्बपुच्छम् आस्फोटयामास चुचुम्बपुच्छम् ननन्दचिक्रीड जगौ जगाम ननन्दचिक्रीड जगौ जगाम आस्फोटयामास चुचुम्बपुच्छम् आस्फोटयामास चुचुम्बपुच्छम् ननन्दचिक्रीड जगौ जगाम ननन्दचिक्रीड जगौ जगाम स्तम्भानरोहन्निपपात भूमौ स्तम्भानरोहन्निपपात भूमौ निदर्शयन् स्वां प्रकृतिं कपीनाम् निदर्शयन् स्वां प्रकृतिं कवीनाम् स्तम्भानरोहन्निपपात भूमौ स्तम्भानरोहन्निपपात भूमौ निदर्शयन् स्वां प्रकृतिं कपीनाम् निदर्शयन् स्वां प्रकृतिं कवीनाम् आस्फोटयामास चुचुम्बपुच्छम् ननन्दचिक्रीड जगौ जगाम स्तम्भानरोहन्निपपात भूमौ निदर्शयन् स्वां प्रकृतिं कवीनाम् इत्यार्षे श्रीमद् रामायणे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे मन्दोदरी दर्शनं नाम दशमः सर्गः जानकीकान्तस्मरणम् राम राम